प्रिय भक्तों, क्या आप जानते हैं कि एक ऐसा मंत्र है जिसके बारे में कहा जाता है कि वह सफलता के रास्ते की हर बाधा को दूर कर सकता है। डर, नकारात्मक ऊर्जा और बार बार की असफलताएं, क्या सच में इन सब का कोई आध्यात्मिक समाधान है? नमस्कार भक्तों, आप लोग कैसे हो? प्रभु की कृपा से आप सुखी होंगे, स्वस्थ होंगे। आप सभी को हमारे निश्चल भक्ति खोज चैनल पर हार्दिक स्वागत है। आज हम बात करने वाले हैं सर्व बाधा निवारण ऋषि दुर्वासा मंत्र के बारे में। यह मंत्र प्राचीन ऋषि दुर्वासा द्वारा दिया गया एक अत्यंत शक्तिशाली साधना मंत्र माना जाता है, जो जीवन में सफलता, सुरक्षा और आत्मबल प्रदान करता है। हम सभी अपने जीवन में कभी न कभी ऐसी बाधाओं का सामना करते हैं जिनका कोई स्पष्ट कारण समझ नहीं आता। कभी डर हमें आगे बढ़ने से रोकता है, कभी आत्मसंदेह हमारे विश्वास को तोड़ देता है और कभी बाहरी परिस्थितियां जैसे विरोधी लोग, नकारात्मक ऊर्जा या बार बार काम बिगड़ जाना। बहुत प्रयास करने के बाद भी जब सफलता हाथ नहीं आती तो मन टूटने लगता है। ऋषि दुर्वासा मंत्र केवल शब्दों का समूह नहीं है भक्तों, यह एक ऊर्जात्मक कवच की तरह कार्य करता है। सर्व बाधा निवारण का अर्थ है सभी प्रकार की बाधाओं का नाश। इस मंत्र का नियमित जाप मन को स्थिर करता है, नकारात्मक शक्तियों को दूर करता है और व्यक्ति के भीतर अद्भुत आत्मविश्वास जगाता है। इसे प्रातः ब्रह्म मुहूर्त में या रात्रि में शुद्ध मन से जपने या सुनने पर विशेष प्रभाव देखा गया है। एक साधक की कहानी सुनिए भक्तों, जो बरसों से अपने कर्म में असफलता का सामना कर रहा था। हर प्रयास विफल हो रहा था, मानो कोई अदृश्य बाधा रास्ता रोक रही हो। जब उसने श्रद्धा और नियम से ऋषि दुर्वासा सर्व बाधा निवारण मंत्र का 21 दिनों तक जाप किया तो धीरे धीरे परिस्थितियां बदलने लगी। रुके हुए काम बनने लगे, डर समाप्त हुआ और आत्मविश्वास वापस लौट आया। भक्तों, यही है इस मंत्र की शक्ति। आज हमने जाना कि सर्व बाधा निवारण ऋषि दुर्वासा मंत्र कैसे जीवन की बाधाओं को हटाकर सफलता का मार्ग प्रशस्त करता है। श्रद्धा, संयम और निरंतरता, यही इसकी शक्ति की कुंजी है। अगर आपने भी इस मंत्र का जाप किया है या करना चाहते हैं तो अपना अनुभव कमेंट में जरूर साझा करें भक्तों, और ऐसे ही शक्तिशाली आध्यात्मिक साधनाओं के लिए हमारा अगला वीडियो जरूर देखें। जय सनातन धर्म, जय ऋषि दुर्वासा। तो चलिए भक्तों, मंत्र 1 से 8 बार श्रवण करते हैं और जीवन के हर क्षेत्र में सफलता प्राप्त करने का प्रयास करते हैं। वह सर्व बाधा निवारण ऋषि दुर्वासा मंत्र है। ओम नमो भगवते ऋषि दुर्वासाय सर्व बाधा निवारणाय स्वाहा। ओम नमो भगवते ऋषि दुर्वासाय सर्व बाधा निवारणाय स्वाहा। ओम नमो भगवते ऋषि दुर्वासाय सर्व बाधा निवारणाय स्वाहा। ओम नमो भगवते ऋषि दुर्वासाय सर्व बाधा निवारणाय स्वाहा। ओम नमो भगवते ऋषि दुर्वासाय सर्व बाधा निवारणाय स्वाहा। ओम नमो भगवते ऋषि दुर्वासाय सर्व बाधा निवारणाय स्वाहा। ओम नमो भगवते ऋषि दुर्वासाय सर्व बाधा निवारणाय स्वाहा। ओम नमो भगवते ऋषि दुर्वासाय सर्व बाधा निवारणाय स्वाहा। ओम नमो भगवते ऋषि दुर्वासाय सर्व बाधा निवारणाय स्वाहा। ओम नमो भगवते ऋषि दुर्वासाय सर्व बाधा निवारणाय स्वाहा। ओम नमो भगवते ऋषि दुर्वासाय सर्व बाधा निवारणाय स्वाहा। ओम नमो भगवते ऋषि दुर्वासाय सर्व बाधा निवारणाय स्वाहा। ओम नमो भगवते ऋषि दुर्वासाय सर्व बाधा निवारणाय स्वाहा। ओम नमो भगवते ऋषि दुर्वासाय सर्व बाधा निवारणाय स्वाहा। ओम नमो भगवते ऋषि दुर्वासाय सर्व बाधा निवारणाय स्वाहा। ओम नमो भगवते ऋषि दुर्वासाय सर्व बाधा निवारणाय स्वाहा। ओम नमो भगवते ऋषि दुर्वासाय सर्व बाधा निवारणाय स्वाहा। ओम नमो भगवते ऋषि दुर्वासाय सर्व बाधा निवारणाय स्वाहा। ओम नमो भगवते ऋषि दुर्वासाय सर्व बाधा निवारणाय स्वाहा। ओम नमो भगवते ऋषि दुर्वासाय सर्व बाधा निवारणाय स्वाहा। ओम नमो भगवते ऋषि दुर्वासाय सर्व बाधा निवारणाय स्वाहा। ओम नमो भगवते ऋषि दुर्वासाय सर्व बाधा निवारणाय स्वाहा। ओम नमो भगवते ऋषि दुर्वासाय सर्वबाधा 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 निवारणाय स्वाहा।